एकोनविंशदशकः भूम्या दुःखम्। ॐ सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तु ते। पुराधरा दुर्जन भारदीना समं सुरभ्या विबुधैश्च देवी विधिं समेत्य स्वदशामुवाच स चानय क्षीरपयोनिधिं तान्। स्तुतो हरिः पद्मभवेन सर्वं ज्ञात्वाखिलान् साञ्जलिबन्धमाह। ब्रह्मन् सुरानैव वयं स्वतन्त्रा दैवं बलीय किमहं करोमि। दैवेन नीतः खलु मत्स्यकूर्म कोलादिजन्मान्यवशोऽहमाप्तः। नृसिंहभावादतिभीकरत्वं हयाननत्वात् परिहास्यताञ्च। जातः पुनर्दाशरथिश्च दुःखात् दुःखं गतोऽहं विपिनान्तचारी। राज्यं च नष्टं दयिता हृता मे पिता मृतोहा प्लवगाः सहायाः। कृत्वा रणं भीममरिं निहत्य पत्नीं च राज्यं च पुनर्गृहीत्वा दुष्टापवादेन पतिव्रतां तां विहाय दुर्यशसाभिषिक्तः। यदि स्वतन्त्रोऽस्मि ममैव मार्तिः न स्याद्वयं कर्मकलापबद्धाः। सदापि मायावशगास्ततोऽत्र मायाधिनाथां शरणं व्रजामः। इतीरितैर्भक्तिविनम्रशीर्षैः निमीलिताक्षैर्विबुधैः स्मृता त्वं। प्रभातसन्ध्येव जपासु माङ्गी तमो निहन्त्री च पुरस्थिताथ। जाने दशाम्बो वसुदेवपुत्रो भूत्वा हरिर्दुष्टजनान् निहन्ता। तदर्थशक्तिरहमस्य दद्याम् अंशेन जायेय च नन्दपुत्री। यूयं च साहाय्यममुष्य कर्तुम् अंशेन देवा दयिता समेताः। जायेध्वमुर्व्यां जगतोऽस्तु भद्रम् एवं विनिर्दिश्य तिरोदधात। विचित्रदुष्टासुरभावभार निपीडितं मे हृदयं महेशि। अत्रावतीर्येदमपाकुरु त्वं माता हि मे ते वरदे नमोऽस्तु। ॐ श्रीमात्रे नमः।